ततः स्वपुरमायातो निज देशाधिपोऽभवत्। आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः। ततः स्वपुरमायातो निज देशाधिपोऽभवत्। आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः। अमत्तैर्बलिभिः दुष्टे दुर्बलस्य दुरात्मभिः। कोशो बलाच्च परिहृतं तत्रापि स्वपुरे ततः। ततो मृगय व्याजेन हृतः साम्यः स भूपतिः। एकाकी हयमारुह्य जगाम गहनं वनम्। स तत्राश्रममद्राक्षीत् द्विजवर्यः समेधसः। प्रशान्त श्वापदा।